ॐ पिनाकपाणिये नमः। ॐ श्रीरामाय नमः। ॐ वर्घाय नमः। ॐ अनिरुद्धाय नमः। ॐ शूलपाणवे नमः। ॐ नृसिंहाय नमः। ॐ त्रिपदगात्र जटाकलापाय नमः। ॐ मुराहराय नमः। ॐ ईशाय नमः। ॐ राघवाय नमः। ॐ उरगाभरणाय नमः। ॐ पद्मनाभाय नमः। ॐ उग्राय नमः। ॐ मधुसूदनाय नमः। ॐ पिनाकपतये नमः। ॐ यादसे नमः। ॐ प्रमादिपायनाय नमः। ॐ नारायणाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ द्वैस्यकनाथाय नमो अच्युताय नमः। ॐ कामासत्रवे नमः। ॐ अब्जपाणाय नमः। ॐ दिग्विसनाय नमः। ॐ चक्रपाणिये नमः। ॐ भूतेशाय नमः। ॐ ब्रह्मण्ये देवाय नमः। ॐ शर्वाय नमः। ॐ मुकुन्दाय नमः। ॐ विश्वेश्वराय नमः। ॐ सनातनाय नमः। ॐ त्रिनेत्राय नमः। ॐ रावणारये नमः। ॐ श्रीकण्ठाय नमः। ॐ धर्मादुरीकरणाय नमः। ॐ शम्भवे नमः। ॐ कमलाधीशाय नमः। ॐ ईशानाय नमः। ॐ मधुपतये नमः। ॐ मृडाय नमः। ॐ धरणीधराय नमः। ॐ अन्धकहरणाय नमः। ॐ शारदपाणवे नमः। ॐ मुरारये नमः। ॐ विष्णवे नमः। ॐ नीलकण्ठाय नमः। ॐ वैकुण्ठाय नमः। ॐ देवदेवाय नमः। ॐ मधुरिपवे नमः। ॐ त्रिलोचनाय नमः। ॐ कैट बरिपवे नमः। ॐ चन्द्रचूडाय नमः। ॐ शशिनाशाय नमः। ॐ गिरीशाय नमः। ॐ लक्ष्मीपतये नमः। ॐ त्रिपुरारये नमः। ॐ वसुदेव सूनवे नमः। ॐ त्रक्षाय नमः। नाना पार्वती समेत चंद्रमौळीश्वर पार्वती समेत चंद्रमौळीश्वर स्वामी देवताभ्यो नमः। सायं संध्या प्रदोषकाले नानाविध परिमल पत्र पुष्प अक्षतान् समर्पयामि। ॐ।